आरम्भं कुर्मः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। उच्चारणं कुर्मः। द्वितीयस्य अध्यायस्य प्रथमावल्ली प्रथममन्त्रतः उच्चारणम्। पराञ्चिखानि व्यतृणत् स्वयंभूः पराञ्चिखानि व्यकृणत् स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन् तस्मात् पश्यन्नान्तरात्मान् कश्चिद्धीरः प्रत्यगात्मानमैक्षत् कश्चिद्धीरः प्रत्यगात्मानमैक्षत आवृत्तचक्षुरमृतत्वमिच्छन् आवृतचक्षुरमृतत्वमिच्छन् पराचः कामाननुयन्ति बालाः कामाननुयन्ति बालाः ते मृत्योर्यन्ति विततस्य पाशम् ते मृत्योर्यन्ति विततस्य पाशम् अथ धीरामृतत्वं विदित्वा धीरामृतत्वं विदित्वा ध्रुवमध्रुवेष्विह न प्रार्थयन्ते ध्रुवमध्रुवेष्विह न प्रार्थयन्ते येन रूपं रसं गन्धम् येन रूपं रसं गन्धं शब्दान् स्पर्शांश्च मैथुनान् मैथुनान् एतेनैव विजानाति एतेनैव विजानाति किमत्र परिशिष्यते
किमत्र किमत्र परिशिष्यते परिशिष्यते एतद्वै तत् एतद्वै तत् स्वप्नान्तं जागरितान्तं स्वप्नान्तं स्वप्नान्तं जागरितान्तं जागरितान्तम् चोभौ येनानुपश्यति चोभौ येनानुपश्यति येनानुपश्यति महान्तं विभुमात्मानं महान्तं महान्तं विभुमात्मानम् विभुमात्मानं मत्वा धीरो न शोचति मत्वा मत्वा धीरो धीरो न न शोचति शोचति य इमं मध्वदं वेद य इमं इमं मद्वदं मद्वदं वेद वेद आत्मानं जीवमन्तिकात् आत्मानं आत्मानं जीवमन्तिकात् जीवमन्तिकात् ईशानं भूतभव्यस्य ईशानं भूतभव्यस्य भूतभव्यस्य न ततो विजुगुप्सते न न ततो ततो विजुगुप्सते विजुगुप्सते एतद्वै तत् एतद्वै एतद्वैतत् तत् यः पूर्वं तपसो जातम् यः यः पूर्वं तपसो पूर्वतपसो जातम् जातम् अद्भ्यः पूर्वमजायत अद्य अद्य पूर्वमजायत पूर्वमजायत गुहां प्रविश्य तिष्ठन्तम् गुहां गुहां प्रविश्य प्रविश्य तिष्ठन्तम् तिष्ठन्तम् यो भूतेभिर्व्यपश्यत यो यो भूतेभिर्व्यपश्यत भूतेभिर्व्यपश्यत एतद्वै तत् एतद्वै एतद्वैतत् तत् या प्राणेन सम्भवति या या प्राणेन प्राणेन सम्भवति सम्भवति अदितिर्देवतामयी अदितिर्देवतामयी देवतामयी गुहां प्रविश्य तिष्ठन्तीम् गुहां प्रविश्य प्रविश्य तिष्ठन्ति तिष्ठन्ति या भूतेभिर्व्यजायत या भूतेर्व्यजायत भूतेर्व्यजायत एतद्वै तत् एतद्वै तत् एतद्वैतत् एवम् अध्यायस्य आरम्भतः एव आचार्यः नचिकेतसं प्रति वदन्नस्ति। अयमात्मा येन एव एतत् सर्वमपि सम्भवति इत्युक्ते सृष्टेः उत्पत्तितः आरभ्य सृष्टौ यदपि अस्ति सर्वेषां बोधः अनुभवः अनुभूतिः यत्किमपि कार्यमस्ति तस्य पृष्ठतः शक्तिः यद्बोद्धव्यं तदर्थं ज्ञानशक्तिः यत्कर्तव्यं तदर्थं क्रियाशक्तिः एतत् सर्वं परमात्मतत्त्वमेव अस्ति तदेव बोद्धव्यम् अस्ति। भवतः प्रश्नस्य उत्तरम् एतदेव अस्ति इति एकैकं कृत्वा अत्र विस्तृततया यमराजः नचिकेतसं प्रति सर्वं बोधयन् अस्ति। अत्र इदानीम् अग्रे एतमेव अंशम् अष्टमे मन्त्रे पुनः बोधयति। एतमेव अंशम् इत्युक्ते अयमेव हिरण्यगर्भः यः सर्वप्राणेषु व्यष्टितया अपि वर्तते सः एव हिरण्यगर्भः इदानीम् अन्य विशेषणेन अन्येन नाम्ना अन्येन पदेन अत्र पुनः किंचित भिन्न रीत्या अयमेव परमात्मा उच्यते इति। अतः भाष्ये एकं पदमस्ति किं च इति।
किंच अर्थात अपरं च अन्यदपि अत्र वक्तुं गच्छति यमराजः। आदौ मन्त्रं पश्यामः। अरण्योर्निहितो जातवेदा अरण्यो निहितो जातवेदा गर्भ इव सुवृतो गर्भिणीभिः गर्भ इव सुवृतो गर्भिणीभिः हे दिव ईज्यो जागृवद्भिः दिव ईदो जागृवद्भिः हविष्मद्भिः मनुष्येभिरग्निः हविष्मद्भिरग्निः एतद्वै तत् अरण्यो निहितो जातवेदा इव सुवृतो गर्भिणीभिः दिवे दिव ईद्यो जागृवद्भिः हविष्मद्भिर्मनुष्येभिरग्निः एतद्वैतत् पुनः एक बार अरण्योर्निहितो जातवेदा अरण्यो निहितो जातवेदा गर्भ इव सुभृतो गर्भिणीभिः इव सुवृतो गर्भिणीभिः दिवे दिव ईज्यो जागृवद्भिः दिवे दिव ईद्यो जागृवद्भिः हविष्मद्भिर्मनुष्येभिरग्निः हविष्मद्भिरग्निः एतद्वै तत् अरण्योः एकैकं पदं पश्यामः। अरण्योः निहितः जातवेदाः गर्भः इव सुभृतः गर्भिणीभिः दिवे दिवे ईज्यः जागृवद्भिः हविष्मद्भिः मनुष्येभिः अग्निः एतत् वै तत् इति पदच्छेदः। अन्वयः पश्यतु गर्भिणीभिः इति पदमस्ति। गर्भिणीभिः सुभृतः गर्भः इव गर्भिणीभिः सुभृतः गर्भः इव अरण्योः निहितः जातवेदा अरण्योः निहितः जातवेदा जातवेदा जातवेदाः विसर्गं स्थापयामि लोपस्य कारणं जातवेदाः जागृवद्भिः हविष्मद्भिः मनुष्येभिः मनुष्येभिः इति विशेषणमस्ति तस्य इति विशेष्यमस्ति तस्यैव विशेषणद्वयमस्ति जागृवद्भिः हविष्मद्भिः अतः मनुष्येभिः विशेषणं पूर्वं स्थापयामः जागृवद्भिः हविष्मद्भिः मनुष्येभिः अग्निशब्दः पूर्वमत्र नेतव्यः जातवेदाः अग्नि अग्निशब्दस्यैव तत्र विशेषणमस्ति जातवेदा तो जातवेदा अग्नि अग्नि अग्निशब्दः पूर्वं नेतव्यः। पुनः पश्यामः गर्भिणीभिः सुभृतः गर्भः इव अरण्योः निहितः जातवेदाः अग्निः
जागृवद्भिः हविष्मद्भिः मनुष्येभिः दिवे दिवे ईड्यः इति अन्वयः। एतत् वै तत्। प्रतिपदम् एकवारम् अर्थं पश्यामः। गर्भिणीभिः, गर्भिणी, गर्भिणी अर्थात गर्भवती, यथा गर्भवती महिला भवति तद्वत् गर्भिणीभिः अर्थात गर्भवतीभिः सुभृतः, सुभृतः भ्रिय पालन पोषणे धातु अस्ति, तस्मात् सुभृतः कर्मणि भूतकृदन्ते निष्ठायां सुभृतः, सु अर्थात् सुष्ठु सम्यक् भृतः, धृतः पुष्टः पोषितः इत्यर्थः सुभृतः अर्थात् सुपुष्टः। सुभृतः एतस्य अर्थः भवति सुपुष्टः। गर्भः गर्भः इव, इव अर्थात यथा। अरण्योः, अरणिः शब्दः अस्ति, अरणि शब्द, अरणि शब्दस्य अत्र षष्ठ्यन्तं सप्त्यन्तं द्विवचने भवति अरण्योः। अरण्योः अर्थात अरणिद्वयस्य मध्ये, अरण्योः अरणिद्वयस्य मध्ये अथवा अरणिद्वयोः इति पर्यायवाची शब्दः। निहितः, निहितः इत्युक्ते स्थितः। जातवेदाः, जातवेदाः अग्निः, अग्नेः एव नाम अस्ति जातवेदाः। जातवेदाः अग्निः अर्थात हव्यवाहनः अग्निः। यज्ञ संबंधी अस्ति, अतः हव्यवाहनः इति अग्नेः नाम इत्यपि। निरुक्तौ एवं उच्यते पावनात् पावकश्चासि, हे अग्निः त्वं सर्वमपि पावनं करोति, सर्वं पूवीकरोति, पवित्रं करोति, पवित्रीकरोति, तस्मात् त्वं पावकः असि, पावकः इति उच्यते। पावनात् पावकश्चासि वहनात् हव्यवाहनः, वहनं करोति, वहनं करोति अर्थात यज्ञादिषु यदा आहुतिः दीयते तदा आहुतिं स्वीकृत्य तं तं देवं प्रति अयमेव अग्निः तत्र नयति। सर्वेषां देवानां भागं तत्र देवानां पुरतः उपस्थापयति। अतः वहनात् हव्यवाहन, वहनं करोति, तस्मात् हव्यवाहनः इति उच्यते। अतः पावनात् पावकश्चासि वहनात् हव्यवाहनः। वेदास्तदर्थं जाता वै, जात वेदास्ततो ह्यसि। वेदाः तदर्थं जाताः, तस्मात् जातवेदाः। वेदाः तदर्थं जाताः तस्मात् जातवेदाः इत्युक्ते किम्? वेदाः सर्वप्राणिनां कृते यज्ञयागादीनां विधानं कुर्वन्ति। वेदेषु किं तत् किं फलं, प्राणिनः जीवाः सर्वेपि मनुष्याः यज्ञयागादिकं यत् कुर्वन्ति तस्य कुत्र तत्सर्वं नेतव्यं, तस्य किं फलं भवति, तत्फलं तस्मै अथवा तेभ्यः सर्वेभ्यः यत् दातव्यं तत्सर्वं भवान् जानाति। अर्थात सर्वप्राणिनां यज्ञयागादि कर्मणां फलं जानाति। यस्मात् तस्मात् कारणात् अर्थात एक पुनः यस्मात् फलम् इत्यादिकं सर्वं कर्मफलं जातं तदपि जानाति। यस्मात् अर्थात यस्मात् वेदात् एतत् सर्वं जातमस्ति, अथवा यैः कर्मभिः वेद द्वारा निर्दिष्ट कर्मभिः एतत् सर्वं जातमस्ति, तस्मात्
जातवेदाः इति अग्नेः नाम अस्ति। जातवेदाः अर्थात अव्यवाहनः अग्निः। जागृवद्भिः, जागृवद्भिः अर्थात जागृतैः इत्युक्ते यः जागृतः अस्ति सः तद्वान् इति जागृतवत् अर्थात जागृतवान् यः जागरितवान् अस्ति सः तस्य कृते उच्यते तृतीयान्तम् अस्ति बहुवचने अस्ति जागृतवद्भिः जागृवद्भिः इति। जागृतैः जागृतैः इत्युक्ते जागरूको भव इति वयं वदामः इत्युक्ते प्रमादरहितः भव इत्यर्थः। तस्य अर्थः अभवत् अप्रमत्तैः इति। हविष्मद्भिः हविष्मत् हविष्मत् इत्युक्ते हविषा यस्य पार्श्वे अस्ति सः हविष्मत् यथा धनम अस्य अस्ति इति धनवान् बुद्धिः अस्य अस्ति इति बुद्धिमान् तथैव हविषा अस्य अस्ति इति हविष्मत् हविषा युक्तः इति। इत्युक्ते आज्यमद्भिः आज्यम तस्य समीपे अस्ति इति आज्यमद्भिः आज्यवान् अस्ति हविष्मान् अस्ति हविष्मान् हविषा अस्ति आज्यवान् आज्यमस्ति अतः हविष्मद्भिः आज्यमद्भिः इति। इत्युक्ते अयमपि विशेषणम् एतदपि विशेषणमस्ति कस्य मनुष्यस्य मनुष्येभिः मनुष्येभिः इति छान्दस् प्रयोगः अस्ति मनुष्यैः मनुष्येभिः इति वैदिकं लौकिकं किं भविष्यति मनुष्यैः। दिवे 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 अर्थात दिनं दिनं प्रतिदिनम् अर्थात आर्निशम् आहारः अहनि अहनि इति। ईड्यः ईड्यः अर्थात स्तुत्यः वन्द्यः एतत् वै तत् तद् एव एतत् प्रश्नोत्तरम् इति। एवम् अन्वयः इदानीं सामान्य अर्थः कः अयम् एषः यः अग्निः अयम् अग्निः यः हव्यवाहनः अस्ति यज्ञ समये अयम् अग्निः प्रगटीकृतः भवति। यदा प्रगटीकृतः भवति तदानीम् आदौ अग्निः अति स्वल्परूपेण भवति। तदा तस्य अग्नेः रक्षणं क्रियते। तस्य अग्नेः यदा रक्षणं क्रियते तदा सः एव अग्निः अनन्तरं प्रदीप्तः भवति। प्रदीप्तः अग्निः तस्मिन् यदा हूयते हवनं क्रियते तदा सः अग्निः तत् हुतं सर्वम् अपि देवान् प्रति नयति। परन्तु देवान् प्रति नेतुम् अर्थात हुतं सर्वं भस्मीसात् कर्तुम् अग्निः आदौ रक्षितः भवति। यथा अग्निः रक्षितः भवति कथं रक्षितः भवति अग्निः तस्य कृते एव अन्य दृष्टान्तम् इत्यादिकं दीयते वयं विस्तृतं पश्यामः। इदानीं तात्पर्यं किमस्ति यथा गर्भधारणं कुर्वद्भ्यः स्त्रीभ्यः अर्थात महिलाः याः भवन्ति ताः यथा गर्भस्य पोषणं कुर्वन्ति यथा अग्निकर्मणि प्रवृत्ताः ऋत्विज इत्यादि ऋत्विजः अथवा ते एते ब्राह्मणाः वैदिकाः कर्मिणः
ते अग्ने यदा आह्वानं कुर्वन्ति, अग्निं यदा प्रकटयन्ति, आदौ ते यथा रक्षणं कुर्वन्ति तथैव, इत्युक्ते ते यथा तद् विषये जागरूकाः भवन्ति तथैव एतद् यद् ज्ञानं गुरुभिः उपदिश्यते तत् ज्ञानम् अस्माभिः तथैव तस्य रक्षणं करणीयम्। इत्युक्ते तद् रक्षितं ज्ञानं पुष्टं भवेत्, अन्यथा संसारे आदौ एतस्य अध्यायस्य प्रथममन्त्रे यथा उक्तं पराञ्चिखानि व्यतृणत् स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन्, अत्र इन्द्रियाणि सर्वाणि बहिर्मुखानि सन्ति, वारं वारं बहिरेव गच्छन्ति, द्रष्टुं पर्याप्तं जगति सर्वम् एतत् चित्रविचित्रं जगदस्ति, पुनः एतस्य जगतः संस्काराः अपि अनादिकालतः सन्ति। तस्मिन् एतादृश अवस्थायाम्, इत्युक्ते यत्र वायुः एव सर्वत्र वाति तत्र दीपस्य रक्षणम्, एतादृशम् एषा स्थितिः। यत्र जलमेव सर्वत्र जलं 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 जलमयमस्ति, जलप्रवाहः अस्ति, तत्र कथंचित् अपि तस्मात् तस्य स्वस्य रक्षणं, यथा यथा अग्निः प्रदीप्तः अस्ति तत्र कश्चन स्वस्य रक्षणं करोतु। इत्युक्ते सर्वत्र पश्यामः चेत् एषा एव स्थितिः अस्ति। तस्मिन् उपदेशद्वारा यत् प्राप्तं, गुरुः गुरुणा यदुपदिष्टं यत् प्राप्तं तस्य रक्षणं शिष्येन करणीयम् इति भावः अत्र दर्शितः भवति। अत्र अग्निशब्दः अस्ति। अग्निशब्दः सामान्यतः अस्माकं भारतीयपरम्परायां बहुषु सन्दर्भेषु उपयुज्यते, यथा जाठराग्निः, भूताग्निः, वडवाग्निः, ज्ञानाग्निः इति भिन्न भिन्न पदैः अग्निशब्दः संबोध्यते, उच्यते, संबुध्यते। वयमपि वदामः, भगवद्गीतायामस्ति, भगवान् स्वयं किं वदति, अग्निस्वरूपेण अहमेव अस्मि इति। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। तत्रापि अग्निशब्दः अस्ति। जाठराग्निः, भूताग्निः सर्वभूतेषु, ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते अर्जुन, तदपि उच्यते। एतद् ज्ञानम्, इदं ज्ञानम् अग्निस्वरूपेण वर्तते। यथा अग्निः सर्वमपि भस्मसात् करोति तथैव ज्ञानम् अविद्याम्, अविद्या काम कर्म इत्यादिकं सर्वम्, अर्थात् सपरिवारा अविद्या अपि नष्टा भवति एतेन इति। एवं भिन्न भिन्न रूपेण अग्निशब्दः प्रयुज्यते। अध्यात्मदृष्ट्या वयं पश्यामः चेत् अध्यात्मे अपि ज्ञानाग्निः प्रकटीक्रियते। अस्माभिः गुरुपदेशेन, गुरोपदेशेन अस्माभिः अपि अस्माकं अन्तः बुद्धौ अग्निः प्रज्वाल्यते, ज्ञानाग्निः प्रज्वाल्यते। अत्रापि कथं भवति, यथा यज्ञयागादिषु अरणिमन्थनद्वारा अग्निः उत्पाद्यते तथैव अत्रापि गुरुशिष्यद्वारा, गुरुः एकः अरणिः, शिष्यः अपरः अरणिः, अर्थात् गुरोः उपदेशः, तस्य सततं चिन्तनं मंथनं शिष्यः करोति। तदर्थमुच्यते शास्त्रेषु प्रवचनं संधानं, तैत्तरीय उपनिषदि आगच्छति। अर्थात् विचार रूप मंथनेन व्यापक परमात्मा अस्ति, तेन परमात्मना ज्ञानाग्निः प्रकटितः भवति। यथा यज्ञकुंडे अरणिद्वारा प्रकटीभूते अग्नौ हविषा भस्मसात् भवति, तद्वत् गुरोः उपदेशेन हविषा इव
सपरिवारा अविद्या अपि नष्टा भवति, ज्ञानाग्नौ भस्मसात् भवति। परमात्म स्वरूपम तथा एतद् यदा उच्यते अग्निः, तदा अग्निः तत्र न उत्पाद्यते, अपितु प्रगटीक्रियते। तथैव गुरोः उपदेशेन अयम् एतद् यत् इत्युक्ते एतद् यत् परमात्म ज्ञानम् इदं यदुत्पन्नं तद् न उत्पन्नम् अपितु प्रकटितम् इति अस्माभिः बोद्धव्यम्। पुनः गुरोः ज्ञानं शिष्यस्य ज्ञानं, ज्ञानद्वयमपि भिन्नं भिन्नम् अस्ति इत्यपि नास्ति। तदेकमेव ज्ञानं, यत् ज्ञानं गुरोः तदेव शिष्यस्य। उदाहरणं यथा पुत्रः अस्ति, माता मातुः यथा पुत्रः तथैव पिता पितुः अपि तथैव पुत्रः। पुत्रः तु एकः एव अस्ति, मातुरपि अस्ति पितुरपि अस्ति, तथैव ज्ञानं तु एकमेव अस्ति। गुरोः यत् ज्ञानं शिष्यस्यपि ज्ञानं तदेव अस्ति, अर्थात् तदेकमेव परमात्म तत्त्वम् इति। एवं तत्र एतत् परमात्म तत्त्वं तत्र उत्पाद्यं नास्ति, वर्तते, तदेव ज्ञानं तत्र प्रकटितं भवति। अर्थात् नूतनतया किमपि ब्रह्मज्ञानम् उत्पन्नम् इति नास्ति, तदेव ब्रह्मज्ञानं यत् अज्ञाततया आसीत् इदानीं तदहमेव इति अहं बुद्ध्या भवति। एषः एव प्रयासः अत्रापि क्रियते। इदानीं भाष्यं पश्यामः। यः अधियज्ञः यः अधियज्ञः उत्तराधरारण्योः निहितः उत्तराधरारण्योः निहितः स्थितः हितः जातवेदाः अग्निः पुनः सर्वहविषाम् भोक्ता अध्यात्मं च योगिभिः गर्भः इव गर्भिणीभिः अंतर्वर्तिनीभिः अगर्हितान्नपान भोजनादिना यथा गर्भः सुभृतः सुष्ठु सम्यक् भृतः लोकः इति इत्थम् एव ऋत्विग्भिः योगिभिश्च सुभृतः इत्येतत्। तावत् पश्यामः पूर्वम्। अत्र अरण्योर्निहितो जातवेदाः, अरण्योः निहितः एतं पदं बोधयति आदौ। यः अधियज्ञः, उत्तर अधर इत्युक्ते उपरि एका अरणिः, अधः एका अरणिः, अतः उत्तराधर अरणिः। तयोः उत्तराधरारण्योः। यज्ञयागादिषु पूर्वमपि मया उक्तमासीत्, अग्निपेटिकां स्वीकृत्य तत्र अग्निः
न प्रज्वाल्यते स्म। इदानीं प्रायः परम्परायां नास्ति, अथवा बहु अल्पतया एव दृश्यते, अथवा विशिष्य यज्ञादिषु तथा अरणिमन्थनेन अग्निः उत्पाद्यते, इत्युक्ते प्रकटीक्रियते। अन्यथा इदानीं सर्वत्र अग्निपेटिकया पेटिकया अग्निः प्रज्वालितः भवति, अथवा तथा प्रयत्नेन कुर्वन्ति। तत्र अरणिः इत्युक्ते काष्ठः भवति, काष्ठदण्डः। अधः एकः काष्ठदण्डः दण्डः भवति, तत्र एकं लघुछिद्रम् इव कृतं भवति, तद् एवमेव स्थापितः, मध्ये लघुछिद्रम्। काष्ठदण्डं गृहीत्वा कश्चन एकः तिष्ठति, तस्मिन् छिद्रे अपरः एकः दण्डः संस्थाप्यते, पुनः छिद्रे एव किंचित चूर्णम् इत्यादिकमपि स्थाप्यते संस्थाप्यते, येन अग्निः यदा प्रज्वलितः भवति तदा चूर्णं तत् अग्निं गृह्णीयात्। कार्पाशः वा एतादृशं संस्थाप्य पुनः मन्थनं कुर्वन्ति। इत्युक्ते रज्जुद्वारा उपरि कश्चन एकः गृह्णाति, अन्ये एकः अपरस्मिन् पार्श्वे एकः अस्मिन् पार्श्वे, द्वौ अपि एवं मन्थनं कुर्वन्ति। तदेवमेव अटति दण्डः। यदा वेगेन मन्थनं कुर्वन्ति तदा तत्र घर्षणद्वारा अग्निः प्रकटितः भवति, उत्पद्यते इत्युक्ते प्रकटितः भवति। काष्ठयोर्मध्ये कार्पासे च सर्वत्र अग्नितत्त्वं वर्तते, यत् वर्तते तदेव तत्र प्रकटीभूतः भवति। अतः एवं अग्निमन्थनेन अरणिमन्थनमिति उच्यते। अरणिमन्थनेन अग्निः, अयम् अग्निः यदा प्रकटितः, अतः तद्विषये अत्र उच्यते। उत्तर अरणिः अधर अरणिः, द्वयोः अरण्योः निहितः स्थितः। निहितः नितरां तत्र सम्यक्तया वर्तमानः अग्निः, जातवेदाः अग्निः, सः अग्निः। अयम् अग्निः सर्वहविषां भोक्ता, अर्थात तस्मिन् अग्नौ एव आहुतिः दीयते। आहुतिं अथवा आहुतिः भस्मसात् करोति। प्रदत्ता आहुति तां देवान् प्रति, अथवा यं यं देवम् अधिकृत्य आहुति प्रदत्ता अस्ति तं तं देवं प्रति नयति, प्रापयति। अतः हविषा यत् तत्र प्रदीयते तस्य भोक्ता कः? अयम् अग्निः। अध्यात्मं च इत्युक्ते अधियज्ञः, यज्ञे स्थितः अयम् अग्निः। अध्यात्मं च, अध्यात्मं च इत्युक्ते योगी, तथा योगी अपि। योगी अपि किं करोति? योग द्वारा, योगेन स्वात्मनि अन्तः हृदये, अत्र बुद्धिगुहायां विद्यमानः अयं परमात्मा, तं परमात्मानं यदा सः गुरोपदेशेन अभिजानाति, अनन्तरं सः किं करोति? तदेव विचारयति, अर्थात प्राप्त ज्ञानस्य रक्षणं करोति। ईशावास्यं स्मरामः, प्रथमे मंत्रे एव किमासीत्? तेन त्यक्तेन भुञ्जीथाः, तेन त्यक्तेन भुञ्जीथाः, अर्थात तद यत् जगत् अस्ति अनात्मान अनात्मा अनात्मानं सर्वं त्यक्त्वा प्राप्तं यत् ज्ञानम् अस्ति तस्य ज्ञानस्य किं करणीयमस्ति? भुञ्जीथाः इत्युक्ते पालयेथाः। अतः तत्र भुञ्जीथाः एतस्य अर्थं भगवान् भाष्यकारः करोति, पालयेथाः, तस्य ज्ञानस्य रक्षणं करणीयम्। तदेव अत्र तस्यैव गर्भितार्थः अस्ति। इत्युक्ते एतैः, यथा
ये कर्मिणः प्रगटीभूतः यः अग्निः तस्य तथैव ये योगिनः सन्ति ते तैः किं करणीयम् तैः तस्य रक्षणं करणीयम् इत्युक्ते निरन्तरम् इदानीम् एतस्य रक्षणस्य अग्नेः रक्षणस्य कृते पात्रं किमपि स्थापनीयम् गर्भरक्षणाय किं करणीयम् तादृशं भोजनम् इत्यादिकं न स्वीकरणीयम् तादृशाः विचाराः न करणीयाः इति उच्यते तस्मिन् समये तथैव एतस्य परमात्मनः परमात्मज्ञानस्य रक्षणम् इत्युक्ते किम् अतः अग्रे उच्यते ईड्यः ईड्यः अर्थात् निरन्तरं स्तुत्यः स्मरणीयः तदेव ध्यातव्यमिति अग्रे वदिष्यति अतः यथा गर्भः गर्भः इव अर्थात यथा गर्भः गर्भिणीभिः अंतर्वर्तिनीभिः इत्युक्ते अन्तः स्व उदरे यथा गर्भं धृतवती अस्ति सा गर्भिणी किं करोति गर्भं सुष्ठु पालयति अतः कथं पालयति अगर्हितान्नपान भोजनादिना अगर्हितम अन्नम अर्थात गर्हितम इत्युक्ते अशुद्धम अयोग्यम कटु इत्यादि तादृशं भोजनम इति गर्हितम अगर्हितम न गर्हितम इति अगर्हितम अर्थात शुद्धम भोजनम योग्यम भोजनम इति अर्थः योग्यम भोजनम अन्नम योग्यम पानम एतदुभयमपि तदेव अन्नपानादि भोजनादिना किं करोति यथा गर्भः गर्भिणीभिः सुभृतः सुभृतः इत्युक्ते सु इति उपसर्गः अस्ति सु अर्थात सुष्ठु सुष्ठु अर्थात किं सम्यक् सुष्ठु सम्यक् भृतः सुभृतः लोकः अर्थात सर्वः अपि यथा सम्यक्तया एवं रक्षणं करोति किं गर्भम् अथा सुभृतः गर्भः यथा इति इत्थम् एव एवमेव एतेन एव प्रकारेण रक्षणं करणीयं भवति कैः ऋत्विग्भिः योगिभिश्च ऋत्विग्भिः अर्थात अधियज्ञे यथा यज्ञे वर्तमानाः ऋत्विज इत्यादयः ऋत्विजादयः यथा ते अग्नेः रक्षणं कुर्वन्ति तैः अग्नेः रक्षणं तथा करणीयं यथा गर्भं धृतवती माता तथैव योगिनः अपि योगिभिश्च अर्थात वयम् अस्माकं विषये उच्यते अत्र प्रकरणं पश्यामः चेत् नचिकेतसः विषये उच्यते हे नचिकेतः हे नचिकेताः तथैव योगिभिश्च एतत् सुभृतः सुष्ठुभृतः रक्षितः संरक्षितः पालितः पोषितः इति अर्थात प्राप्त ज्ञानस्य सम्यक् रक्षणं कृतं पुनः निरन्तरं तदेव विचारितं चिन्तितं यत् श्रुतं पठितं तस्य एतस्य अर्थः कः अस्ति श्रवणानन्तरं मननं करणीयं मननानन्तरं निदिध्यासनं करणीयम् इति अभिप्रायः अस्ति एवं करणीयः भवति तदग्रे उच्यते भाष्यं पश्यामः किंच दिवे दिवे अहनि अहनि दिवे दिवे अहनि अहनि ईड्यः स्तुत्यः वन्द्यश्च ईड्यः स्तुत्यः वन्द्यश्च कर्मिभिः योगिभिश्च कर्मिभिः योगिभिश्च अध्वरे हृदये च अध्वरे हृदये च
जागृवद्भिः जागरणशीलवद्भिः अप्रमत्तैः इत्येतत् जागृद्भिः जागरणशीलवद्भिः जागरणशीलवद्भिः अप्रमत्तैः अप्रमत्तैः इत्येतत् अविष्मद्भिः आज्यादिमद्भिः अविश्वद्भिः आज्यादिमद्भिः आज्यादिमद्भिः ध्यानभावनावद्भिश्च ध्यानभावनावद्भिश्च मनुष्येभिः मनुष्यैः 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 अग्निः अग्निः एतद्वैतत् तदेव प्रकृतिब्रह्म एतद्वैतत् तदेव ब्रह्म। अत्र किं निर्देष्टुमिच्छति यथा यावता मथनं न क्रियते तावता काष्ठे विद्यमानः अग्निः न प्रकटीभवति सत्यमिति तथैव पूर्वं यथा उक्तं येन रूपं रसं गन्धं सर्वं विजानाति भुक्तम् इत्युक्ते अशितं पीतं यदस्ति तत् सर्वमपि अनुभवति यस्मात् कारणात् सर्वं सम्भवति प्राणनादि क्रियादिकं सर्वं यस्मात् कारणात् सम्भवति इति सर्वमेतत् उक्तम् सः परमात्मा कुत्र अस्ति बुद्धिगुहायाम् अस्ति इति उक्तम् बुद्धिगुहायाम् इत्युक्ते अस्माकं भवतां सर्वेषां मयि त्वयि सर्वत्र विद्यमानः अयं परमात्मा बुद्धिगुहायाम् इति उक्तम् एतदुक्तं चेत् किम् अभवत् ज्ञानम् अभवत् ज्ञानम् अभवत् तर्हि तेन ज्ञानेन किं तस्य शोकमुक्तिः भविष्यति मोहमुक्तिः भविष्यति अर्थात केवलं ज्ञानमात्रेण अस्ति इति यथा अग्नौ चिन्तयतु काष्ठे अग्निः अस्ति इति ज्ञातं ज्ञातं चेत् अग्निः प्रकटिता भविष्यति किं करणीयं भविष्यति मन्थनं करणीयं मन्थनेन अग्निः प्रकटिता भवति अर्थात यावता मन्थनं न क्रियते तावता काष्ठे विद्यमानः अग्निः प्रकटितः न भवति एवमेव परमेश्वरः कणे कणे वर्तते इति उच्यते एवं एतद् ज्ञातं चेत् तेन एतावता ज्ञानमात्रेण किम् अज्ञाननाशः भविष्यति विद्यानाशः भविष्यति शोकमोह निवृत्ति भविष्यति जन्म मरण प्रक्रिया समाप्ता भविष्यति नैव अतः सर्वेपि उपायाः तं परमेश्वरं प्रकटयितुं करणीयाः भवन्ति वयं जानीमः पुराणेषु कथासु भागवतादिषु सर्वत्र किमुच्यते ऋषयः तपः कृतवन्तः कति वर्षाणि मुनयः तपः आचरितवन्तः कति वर्षाणि युग युगान्तरं कृतवन्तः इत्युक्ते कति युगपर्यन्तं कृतवन्तः कदाचित् दशसहस्रवर्षाणि कदाचित् इतोपि अधिकमपि बहूनां विषये उल्लेखः क्रियते एवं ते तपः आचरन्ति जीवने सावधानतया प्रतिक्षणं सर्वमपि कर्म यज्ञवत् कर्तव्यम् अतः अत्र तस्मिन् विषये अग्रे उच्यते पश्यामः भाष्यम् एकवारं किं च अर्थात अपरं च दिवे दिवे इत्युक्ते अहनि अहनि प्रतिदिनम् इत्यर्थः ईड्यः इत्युक्ते स्तुत्यः वन्द्यः कैः कर्मिभिः योगिभिश्च अर्थात ये कर्मिणः सन्ति यज्ञयागादिकं कुर्वन्ति तैः ये योगिनः सन्ति तैः कर्मिभिः योगिभिश्च कर्मिभिः कुत्र स्तुतिः करणीया
अध्वरे यज्ञयागादिषु योगिभिः कुत्र हृदये एते ये कर्मिणः योगिनः सन्ति ते कीदृशाः जागृवद्भिः जागृवद्भिः अर्थात जागरणशीलवद्भिः अर्थात येषां शीलं स्वभावः कीदृशः जातः अस्ति प्रमादरहितः जातः अस्ति इत्युक्ते साधन चतुष्टय संपन्नाः सन्ति साधन चतुष्टयं किं स्मर्यते महोदय षट् संपत्ति मुख्यत्वम् षट् संपत्ति तु साधन चतुष्टयान्तर्गतम् एकस्य एव साधनस्य संपत्तयः भवन्ति आम् परन्तु साधन चतुष्टयं किम् क्षमा दम उपरति प्रतीक्षा श्रद्धा समाधानम् विवेकः वैराग्यः चतुष्ट संपत्ति मुमुक्षत्वम् एतदस्ति साधनं साधन चतुष्टयं चत्वारि साधनानि अर्थात् विवेकः इति एकं साधनं वैराग्यम् इति अपरं क्षमादि षट्क संपत्तिः इति तृतीयम् अनन्तरं मुमुक्षुत्वं मोक्षो मे भूयात् इति दृढेच्छा इति साधन चतुष्टयम् अस्ति साधन चतुष्टय संपन्नः साधन चतुष्टय संपन्नतामेव अत्र दर्शयति अर्थात यह निरंतरं जागृतः अस्ति इत्युक्ते साधन चतुष्टय संपन्नः अस्ति सः अयं तस्य स्वभावः कीदृशः अभवत् जागृत स्वभावः अस्ति अतः जागरणशीलवद्भिः इति अत्र व्याख्यायां प्रदत्तम् इत्युक्ते किम् अप्रमत्तैः ते अप्रमत्ताः अतः उच्यते अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत् एतद् उच्यते अप्रमत्तः इत्युक्ते निरन्तरं सावधानः कदापि तस्य प्रमादः न सम्भवति इत्येतत् इति अर्थः हविष्मद्भिः हविष्मद्भिः यः यज्ञागादि कर्मणि प्रवृत्तः अस्ति सोऽपि अप्रवृत्तः भवेत् यः श्रवण मनन निधिध्यासने प्रयुक्तः अस्ति सोऽपि अप्रमत्तः भवेत् अतः हविष्मद्भिः अर्थात् आज्यादिमद्भिः आज्यम् इत्यादिकं यस्य समीपे अस्ति यः अस्ति तद्वान् इति ध्यान भावना वद्भिश्च चकारेण योगिनां कृते अर्थात ये योगिनः ये ध्यान भावनावन्तः सन्ति ध्यान भावे सन्ति ते एवं एते के एतादृशैः मनुष्येभिः अर्थात मनुष्यैः किं करणीयम् अयम् अग्निः ईड्यः स्तुत्यः वन्द्यः इति एतदेव भवता पृष्टं भवान् यत् पृष्टवान् आसीत् एतस्मिन् अर्थात् तद्यत् आत्मतत्व विषये प्रश्नः आसीत् तस्य एतद् उत्तरम् इति अग्रे पश्यामः किञ्च किञ्च इत्युक्ते इतोपि अग्रे उच्यते तदेव आत्मतत्त्वं यदुक्तं तद् नवमः मन्त्रः यतश्चोदेति सूर्यः अस्तं यत्र च गच्छति तं देवाः सर्वे अर्पिताः तदुनात्तीति कश्चन एतद्वै तत्
यतस्तोदेति सूर्यः अस्तम्य च गच्छति तं देवा सर्वे देवाः कश्चन इत्येतत् यतः च उदेति सूर्यः अस्तं यत्र च गच्छति तं देवाः सर्वे अर्पिताः तत् तदु न अत्येति कश्चन एतद् वै तत् पदच्छेदः यतः च सूर्यः उदेति यत्र च अस्तं गच्छति तं सर्वे देवाः अर्पिताः तदु कश्चन न अत्येति एतद् वै तत् इति अन्वयक्रमः अस्ति। अर्थात् सोऽयं परमात्मा इदानीम् अत्र यस्य हिरण्यगर्भस्य चर्चा क्रियते सः अयं हिरण्यगर्भः सर्वप्राणाः तस्मात् एव यतः च सूर्यः उदेति। शब्दार्थं पश्यामः एकवारं। यतः च इत्युक्ते यस्मात् च इत्युक्ते प्राणात् यस्मात् प्राणात् हिरण्यगर्भात् इत्यर्थः। सूर्यः इत्युक्ते भास्करः। उदेति इत्युक्ते उदितः भवति। अस्तं गच्छति यत्र च अर्थात् यस्मिन् च अस्तं गच्छति अगोचरः भवति। अगोचरः भवति इति विशिष्य तदा एतदर्थम् उच्यते यत् सूर्यः नष्टः तु न भवति। अस्माभिः विद्यमानैः इतः सः द्रष्टुं न शक्यते। अतः अस्माकं कृते अगोचरः अस्तङ्गतः इत्युक्ते न तु अस्तङ्गतः अगोचरः इति तात्पर्यम्। अगोचरः भवति तम् इत्युक्ते तं प्राणम् आत्मानं सर्वे देवाः इत्युक्ते इन्द्रियादयः सर्वे देवाः अग्न्यादयः वागादयः इत्युक्ते अधिदैवम् अध्यात्मं सर्वम् एते सर्वे अर्पिताः इत्युक्ते स्थिताः नाम संप्रविष्टाः प्रवेशिताः इत्यर्थः। प्रवेशिताः तदु अर्थात् तदात्मानं कश्चित् न अत्येति अतीत्य न गच्छति इति अभिप्रायः। एतद् वै तत् इति तात्पर्यं किमस्ति? सर्वस्यपि जगतः ब्रह्म परमात्मा एव अधिष्ठानमस्ति। इत्युक्ते सर्वं तस्मिन्नेव आश्रितमस्ति। यस्मिन् आश्रितमस्ति तत् त्यक्त्वा आशयः न तिष्ठति। सामान्यमपि उदाहरणं वयं चिन्तयामः चेत् अवगन्तुं शक्नुमः। उदाहरणं यथा पाटलपुष्पमस्ति। पाटलपुष्पस्य सुगन्धिः वर्तते। सुगन्धिः कुत्र वर्तते? पाटलपुष्पे। इत्युक्ते पाटलपुष्पं किमस्ति? आश्रयभूतमस्ति कस्य कृते? तद् यत् गन्धः अस्ति तस्य गन्धस्य कृते। अतः गन्धः तु सूक्ष्मरूपेण भवति। यत् किमपि सूक्ष्मम् अस्ति तत्
तस्य प्रकटनाय अर्थात स्थितेः प्राप्तुं स्थितिं प्राप्तुं स्थित्यर्थं किं करणीयं भविष्यति कस्यचित् आधारः अपेक्षितः अतः तत्पुष्पं विना न तिष्ठति पुष्पं विना न तिष्ठति कदाचित् तस्य पुष्पस्य रसः निष्कास्य तदा रसे गन्धः सः रसः कुत्रचित् वस्त्रे स्थापितः चेत् वस्त्रे रसे विद्यमानः गन्धः इत्युक्ते गन्धस्य कृते आश्रयः अपेक्षितः सर्वेषां कृते आश्रयः अपेक्षितः जगतः आश्रयः अधिष्ठानं तु परमात्मा अस्ति परमात्मानं विना जगत् कुत्र तिष्ठेत् अतः सः एव परमात्मा तस्मिन् परमात्मनि इत्युक्ते तस्मिन् हिरण्यगर्भे विराट स्वरूपे एव चन्द्रः सूर्यः एते सर्वे तारकाः नक्षत्रादयः सर्वमपि न तावदेव पर्वताः नद्यः एतत् सर्वमपि तस्मिन्नेव सन्ति इति वयं पश्यामः इदानीं पर्वताः नद्यः एते सर्वे यदा समाप्ताः भवन्ति चेत् लयं प्राप्नुवन्ति चेत् कुत्र तस्मिन् परमात्मनि एव अर्थात् यस्मात् सर्वेषां यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रविश्यति यत् इत्युक्ते यस्मिन्नेव प्रविशन्ति तिष्ठन्ति अविसंविशन्ति इति तदेव तत् ब्रह्म इत्युक्ते यस्मात् एव सर्वेषाम् उत्पत्तिः यस्मिन् सर्वेषां स्थितिः यस्मिंश्च सर्वेषां लयः अपि इति निर्देष्टुमुच्यते यतस्य सूर्यस्य दृष्टान्तं दत्वा यतः सूर्यः उदेति सः सूर्यः यस्मिंच अस्तमपि गच्छति सः अयं परमात्मा अधिष्ठानं चैतन्यं ब्रह्म यदस्ति परमात्मा तं परमात्मानं एव देवाः सर्वे इत्युक्ते अध्यात्मम् अधिदैवं सर्वमपि प्रतिदेहम् इति देहम् अधिकृत्य अध्यात्मं प्रतिदेहे इत्युक्ते यथा वागिन्द्रियस्य देवता भवति चक्षुरिन्द्रियस्य देवता भवति सर्वेषाम् इन्द्रियाणामपि देवाः तदेव तद् दैवम् अतः सर्वेपि देवाः वागादि इन्द्रियाणि इत्यादि तो सर्वेपि देवाः यस्मिन् अर्पिताः यत्र यथा कथम् अर्पिताः यथा रथस्य चक्रं भवति चक्रे अराः भवन्ति अराः रथस्य चक्रस्य नाभौ स्थिताः भवन्ति तथैव नाभिभूत परमात्मा देहं पश्यामः चेदपि हृदये विद्यमानः परमात्मा अतः यस्य हृदयम् अग्रे वक्तुम् आवश्यकता नास्ति सः गतः एवं तत्र विद्यमानः परमात्मा एव ततः एव सर्वेषाम् इत्युक्ते देहस्य सम्पूर्णमपि आधारः तत्र वर्तते यथा स्थूलदेहे तथैव सम्पूर्णे जगति इत्यर्थः अतः सर्वे तत्र अर्पिताः तत् वस्तुतः तं परमात्मानं कोऽपि उपेक्षां कृत्वा गन्तुं न शक्नोति एकमपि इन्द्रियं तद् विना कार्यं कर्तुं न शक्नोति अतः तत् न कश्चन अत्येति तं परमात्मानं कोऽपि ओवरटेक कर्तुं न शक्नोति इत्यर्थः तद् विना न शक्यते किमपि इति तात्पर्यम् अर्थम् अनन्तरं भाष्यम् अनन्तरं पश्यामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ धन्यवादः स्वामी। धन्यवादः स्वामीजी। धन्यवादः स्वामिनः।
इदानीं धन्यवादः स्वामीजी। अस्माकं दृग्दृश्यविवेकवर्गः यः प्रचलति स्म सः इदानीं सः ग्रन्थः समाप्तः। तस्मिन् स्थाने कठोपनिषदमेव वयं स्वीकुर्मः। अतः कठोपनिषद् एकवारं समाप्ता भवतु, एकवारं पूर्णा भवतु इति कुर्मः। अतः अन्यः ग्रन्थः इदानीं न आरभ्यते। कठोपनिषत् पाठनमेव कक्षाद्वयेपि उभयत्रपि। अतः आगामिनि पर्याये इत्युक्ते भवतां रविवासरे ये भारते सन्ति तेषां सर्वेषां सोमवासरे कक्षाद्वयमपि भवति। द्वितीया कक्षा एषा या अस्ति तत्रापि उपनिषत् पाठनमेव भविष्यति। अस्तु। इदानीं प्रश्नः। दृग्दृश्यविवेकग्रन्थः समाप्तः इति गुरुसमर्पणं वयं कुर्मः। गुरुसमर्पणं वयं कुर्मः इति तत्तु भवतां विषयः अस्ति, तस्मिन् विषये मया कुर्वन्तु। मम तथा कापि अपेक्षा न भवति। अस्माभिः गुरुसमर्पणं करणीयम् इति यावत् स्वल्पं वा तद् कुर्मः, उक्त्वा कुर्मः इति। महोदय अहम् अनन्तरं सन्देशं प्रेषयिष्यामि। तस्मिन् विषये उत्तमः विचारः अस्ति। अहम् अनन्तरं सन्देशं प्रेषयिष्यामि तस्मिन् विषये। नीलभगिनी सन्देशं प्रेषयति सर्वेषां कृते कथं किं करणीयम्। महोदय इदानीं ध्यानप्रक्रिया, ध्यानविषये, ध्यानविधानविषये इतोपि अग्रे नेतुं चिन्तनम् अस्ति वा भवन्तः? इतोपि अन्यरीत्या सगुणध्यानम् इति विषयः अस्ति, कर्तुं शक्यते, परन्तु किमस्ति तद् आन्लैन् बहु न सम्भवति। ममापि ध्यानं कारयितुं ममापि तस्मिन् विषये किञ्चित् अवधानम् आवश्यकम्। अहं यदि नेत्रे निमील्य तिष्ठामि चेत् भवन्तः कथं भवन्ति एकं मम पुरतः सन्ति चेत् समस्या न्यूना भवति। दूरे स्थिताः पुनः बहवः तु मुखं बहुनां न दृश्यते, अतः ते कथम् उपविष्टाः किं कुर्वन्ति। ध्यानार्थं किञ्चित् परिसरः, वातावरणं सर्वम् आवश्यकं भवति। अतः तद्दिने यद्यपि मया कारितं, परन्तु अहं सन्तोषं नानुभूतवान् एव। सम्यक्तया कारयितुं न शक्तवान्, कष्टं भवति। आन्लैन् तत् एकं तु आन्लैन् पाठनमेव कष्टकरम् अस्ति। किन्तु मम एवं मया सदृश जनानां कृते तद् लाभाय भवति एव। अहं एतद् स्वीकृत्य एव भवन्तः एवं साक्षात् रेकार्डिङ्ग् स्वीकृत्य एव अभ्यासं कुर्वती अस्मि। तत्र यद्यद् उक्तं तद् सर्वं मनसि निधाय एवं तदर्थमेव पृष्टवती। अन्याः अपि एवं कुर्वन्ति चेत् तद् भवन्तः चिन्तने यद् उक्तं अहमपि किम् अन्यत्र यदा भवामि तदा ममापि पाठने बहु विक्षेपः भवति। यदा इदानीम् अहं जयपुरस्य आश्रमे अस्मि, तत्रापि विक्षेपः भवति। अहं यदा मनेर्यां भविष्यामि उत्तरकाश्यां, तदा विक्षेपाः न भवन्ति, शान्तिः भवति। पश्यामः, कदाचित् द्वित्राणि दिनानि सततं कर्तुं शक्नुमः। एकं द्वितीयं, भवन्तः सर्वेपि किञ्चित् एकं विषयं नीलभगिनी स्थापयतु, प्लानिङ्ग् कुर्वन्तु। भवद्भिः सर्वैः वर्षे एकवारम् अध्यात्मशिबिरं योजयितुं शक्यते। गङ्गातटम् अत्र अस्माकम् आश्रमे वयं कुर्मः। पद्मकुमारः अपि बहु इच्छति, ते सर्वेपि भविष्यन्ति। अतः प्रत्यक्षं तत्र अन्यूनं 3-4 दिनानि वा कर्तुं शक्यन्ते, न चेत् 1 सप्ताहस्य आयोजनं कर्तुं शक्नुमः।
भवत्सु प्रसादः वा नीलगगने वा अथवा विवेकः वा कोऽपि एकः नेतृत्वं स्वीकरोतु सर्वैषः विचारः विमर्शः आयोजनम् एवं चेतपि किञ्चित् सम्यक् भवति। तस्मिन् समये प्रतिदिनं तत्र ध्यानकक्षा अपि भवति, द्वित्राः कक्षाः भवन्ति, तद्विषये चर्चा अपि भवति, प्रश्नोत्तरमपि भवति। एवम् एकैकं कालं स्थापयित्वा कालांशं स्थापयित्वा वयं सम्यक् अध्यात्मं प्रति चिन्तनं कर्तुं शक्नुमः। इच्छा अस्ति भवन्तः समक्षम् एतत् सर्वं प्राप्तव्यम् इति अनुग्रहः एव। ममापि सन्तोषः भविष्यति प्रत्यक्षं सर्वान् दृष्ट्वा अहमपि आनन्दम् अनुभविष्यामि। अस्तु स्वामीजी, अहं प्रसादमहोदयेन महोदयेन सह चर्चां कृत्वा एतत् कथं नेतव्यं कथं कर्तव्यम् इति किञ्चित् चिन्तनं कृत्वा अहं सूचयिष्यामि। सम्यक्। प्रसाद जी किमपि वदति स्म? प्रसाद येचूर् जी प्रसादः नास्ति, न भवति। अस्तु, सम्यक्। तर्हि मिलामः। मिलामः। धन्यवादः। नमो नमः। नमो नमः। धन्यवादः। ओम नारायण।